मेरी नगरी में आंगन में उत्सव खास है, गुरुदेव पधारे आया चातुर्मास है। मेरी नगरी में आंगन में उत्सव खास है, गुरुदेव पधारे आया चातुर्मास है। मेरी नगरी में आंगन में उत्सव खास है, गुरुदेव पधारे आया चातुर्मास है। गुरु चरणों में रिद्धि सिद्धि का वास है, हाँ वास है, चातुर्मास है। मेरी नगरी में आंगन में उत्सव खास है, गुरुदेव पधारे आया चातुर्मास है। श्री बुद्धनाथ जैन श्वेतांबर मंदिर ट्रस्ट, श्रीनगर, बेंगलुरु। नमो अरिहंताणं नमो सिद्धाणं नमो आयर्याणं नमो उपध्यायाणं नमो वे सप्पसवनं एषो पंचनं कालु सप्प पवप्राणं मंगलानं सप्पसिं वडं मंगलं मंगलं भगवान वीरो मंगलं गौतम प्रभो मंगलं स्थूलभद्रजनुधनुः मंगलम अंगूठे अमृतवशिल्लब्धितणमण्डा श्री गुरु गौतम समरे मनवायुकुलधर सीवेनाथ मंत्रम महानंद सुखाय ओम नमः पार्श्वनाथाय विश्वचिंतामणियते रे धर्मेन्द्र विराट पद्मादेवी गायते शांति तुष्टि महापुष्टि विदायिनी ओम ह्रीं तद्वैल वेताय सर्वाधिव्याधिनाशिने दयाजता के वैज्या के अपराजिता दिशां पालन गृहे श्री विद्यादेवी विरमतः ओम अस्यामुसा नमस्ते लोकनाथं चतुः षष्ठदश वासं चतुर्थमरे संकेश्वर मंगल पाशेन ब्रह्मकल्पतरुकल्प चोरदुष्ट भ्रांतं पूरैः वाचितं नाथ कमठी धरणेन्द्र सुवचनं कर्म कुरुते प्रभोस्तुल्यं प्रतिपाशनतस्य शुभः ओम रोगो जल जन्न विसर चोरारे महेन्द्र गण भय पासजननाम संकीर्तन बसवंती सुपायं स्वाहा ओम भुवन वै वानवंतर जोय समासी भुवनवास्य जे किमिदुक्ष देवाके सुति भुव समन्तु मम स्वाहा। शांति शांतिकर श्रीमां शांतिं सुदनगरो शांतिरेव ददाति शांति शां शांतिर्गृहे गृहे यस्यापि दानमुनिपि सुरे गृहन्ते वृक्षमनुष्यकाले मिष्टान्नपानं करुकर्णकामः स गौतम वच्युतमहितमे ओम अस्यावसानं श्रीमणिपद्धति सतु मम सदा सर्वकार्य सिद्धिं ओम क्रों क्लौं महावीर घंटा गणनोतु स्वाहा। उपसर्गः क्षीयन्ति छिद्यन्ते विघ्नवल्ले मनः प्रसन्नतामति पूज्यमाने जिनेश्वरे सर्वमङ्गलमाङ्गल्यं सर्वकल्याणकारणं प्रधानं सर्वधर्माणां जैनं जयति शासनं। सकल संघों को सभी परिवारों को बहुत बहुत अंतर्दय से आशीर्वाद धर्म लाभ।